శ్రీ సూర్యకవచం శ్రీ బ్రహ్మయామళాంతర్గతం. శ్రీ సూర్య ఉవాచ సాంబ సాంబ మహాబాహో శృణు గుహ్యం సాంబ సాంబ మహాబాహో శృణు మే కవచం శుభం त्रैलोक्यमङ्गलं नाम कवचं परमाद्भुतं यज्ञत्वा मन्त्रभिः सम्यक् फलं प्राप्नोति निश्चितं यद्धृत्वा च महादेवो गणनामधिपो भवत् पठनाद्धारणाद्विष्णु सर्वेषां पाकः सदा एवमिन्द्रादयः सर्वे सर्वैश्वर्यमवाप्नुयात् कवचस्य च ऋषि ब्रह्मा छन्दोनुष्ठस्तथा स्मृतः श्रीसूर्यो देवता चात्र सर्वदेवनमस्कृतः यश आरोग्यमोक्षेषु विनियोगः प्रकीर्तितः प्रणवो मे शिरः पातु हृदिन्मे पातु बालकं सूर्यो व्यान्नयनं द्वन्द्वम् आदित्यं कर्णयुग्मकम् अष्टाक्षरो महामन्त्रः सर्वाभीष्टफलप्रदः ह्रां बीजं मे मुखं पातु हृदयं मे भुवनेश्वरः चन्द्रबिम्बं एकविंशदाद्यं पातु पातु मे गुह्यदेशकम् अक्षरोऽसौ महामन्त्रः सर्वतन्त्रेषु गोपितः शिवो मे वह्निसमायुक्तः वामाक्षी बन्धुभूषितः एकाक्षरो महामन्त्रः श्रीसूर्यस्य प्रकीर्तितः गुह्यात् गुह्यतरो मन्त्रो वाञ्छाचिन्तामणिस्मृतः शीर्षादिपादपर्यन्तं सदा पातुमसूत्तमः इति ते कथितं दिव्यं त्रिषु लोकेषु दुर्लभं श्रीप्रदं कान्तिदं नित्यं धनारोग्यविवर्धनं कुष्ठादिरोगशमनं महाव्याधिविनाशनं त्रिसन्ध्यं यः पठेन्नित्यम् अरोगी बलवान् भवेत् बहुना किमिहोक्तेन यज्जन्मनसि वर्तते तत्सर्वं भवेत् तस्य कवचस्य च धारणात् भूतप्रेतपिशाचाश्च यक्षगन्धर्वराक्षसाः ब्रह्मराक्षसभेताళा न द्रष्टुमपि तं क्षमाः दूरादेव पलायन्ते तस्य सङ्कीर्तनादपि भूर्जपत्रे समालिख्य रोचना गुरुकुङ्कुमैः रविवारे च सङ्क्रान्तौ सप्तम्यां च विशेषतः धारयेत् साधकश्रेष्ठः श्रीसूर्यस्य प्रियो भवेत् त्रिलोहमज्जगं कृत्वा धारयेत् दक्षिणे करे शिखाया माधवः कण्ठे सोऽपि सूर्यो न संशयः इति ते कथितं साम्ब त्रैलोक्ये मङ्गलाभिधं कवचं दुर्लभं लोके तव श्रेयः प्रकाशितम् आज्ञात्वा कवचं दिव्यं यो जपेत् सूर्यमुत्तमं सिद्धिर्न जायते तस्य कल्पकोटिशतैरपि इति श्रीब्रह्मयामळे श्रीसूर्यकवचस्तोत्रं सम्पूर्णम्।